ओम धवलनलिनराजत चंद्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरवन्द्यं मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रवह्न्यर्गनेत्रं स्वकरकलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। यः ध्रिय इति ध्रियः तृप्त्यर्थधातुः प्रीत्यर्थं प्रीत्यर्थं धृस् धातुः ध्रियधातुः आसीत् तस्मिन् का मन प्रत्यये कृते सति धर्मशब्दः निष्पद्यते। तत्र श्रेयस्साधनत्वं योगेन समन्वयं भोजनादिषु प्रयोगः। अत्र भोजनादिषु अपि धर्मशब्दः कथं न भवति। धर्मशब्दस्य श्रुतौ यज्ञे यज्ञादिरेव धर्मः इति अत्र तत्र यज्ञादीनां भोजनादिभ्यः भोजनादिषु अपि धर्मशब्दः भवति श्रेयस्साधनत्वयोगेन। तदनन्तरं श्रेयस्येन यागादीनाम् अपि हेतुत्वात् तदनुकूलव्यापाररूपाणां शेनादीनां हिंसात्वेन दुरितोत्पादनद्वारा निरन्तरतया वैरी विपत्तेः तज्जन्यप्रीतेर्वा निःश्रेयसजनकत्वात् यागादिषु अपि धर्मपदः किमर्थं न उपचर्यते। तत्र हिंसा इति दोषात् प्रायश्चित्तादि प्रकरणं वर्तते। प्रायश्चित्ते भवितव्यः। So प्रायश्चित्तं means प्रायश्चित्तार्थं तत्र न्यूनातिरिक्तं वर्तते इति तत्र भावः, तत्र पूर्णता नास्ति। धर्मशब्दस्य तत्रापि धर्मशब्दस्य सम्यक् संगतिः न लगति। तदनपेक्षभिन्नत्वेन धर्मत्वप्रसङ्गो दोषः स्यात्। एवं तदनन्तरम् अस्माभिः अथातो धर्मजिज्ञासा इत्यत्र धर्मविचार प्रतिज्ञायाः अनन्तरं को धर्म इति विचार्य पर धर्म शब्दार्थ जिज्ञासायां प्रवृत्ते चोदनालक्ष्मणवर्थो धर्म इति सूत्रे यः च्युतप्रेरण इति धातु निष्पन्न चोदना शब्दोक्त प्रवर्तकवाक्यप्रमेयोऽर्थः सधर्म इति तदर्थकथनेन यस्य श्रेयस्साधनत्वं विध्यैकगम्यं तस्यैव धर्मशब्दार्थत्वा अवगमात्। एतावता इत्यस्य प्रयोजनम् एवं भवति यत् धर्मजिज्ञासायाम् एव ब्रह्मजिज्ञासायाः अन्तर्भावः भवितुं न शक्नोति। तो ग्रन्थारम्भ हेतोः नैरर्थक्यं वैयर्थ्यं यत् पुरा प्रतिज्ञातं वादिना तदत्र तत् अत्र निरस्यते। अत्र अथातो धर्म जिज्ञासा वर्तते, अथातो ब्रह्म जिज्ञासा वर्तते। अत्र अथ शब्दस्य तत्र धर्म शब्देन सह वेदाध्ययनात् अपरमेव परेद्युः अधीतम्। इदानीम् अद्य शङ्काचतुष्टयम् अद्य आसीत् ननु तर्हि ब्रह्मणः स्वरूप प्रमाण साधन फलैर् विचारार्थं जन्माद्यस्य यत इत्याद्य एव शास्त्रम् आरभ्यताम्। किमाद्य सूत्रेण अथातो ब्रह्म जिज्ञासा इत्यनेन सूत्रेण किं सूत्रवैयर्थ्यम् आशंकितं वादिना। किमाद्य सूत्रेण इत्याशंक्य तद्व्यावर्त्यम्। ये शंका आद्य सूत्रेण किम् इति शंका यद्वादिना उत्थापिता तस्य व्यावर्तनं भवति शंकाचतुष्टयं प्रदर्शयति। तद्व्यावर्त्यं शंकाचतुष्टयं प्रदर्शयति तदारंभ इत्यादिना। शास्त्रस्य एव अनुबन्धचतुष्टयं तदारंभस्य उपक्रमा अपर्यायस्य प्रथमवृत्तिस्वरूपस्य उपचारेण व्यवदिश्य तदारंभ इति विशेष्य निर्देशः कृतः।
अनुबन्धचतुष्टयं किं भवति? स्वरूप नैवं नैवं अनुचतुष्टयम् आरम्भ भवति संबंधविधेय प्रयोजन फल तद् आरम्भस्य उपक्रमपर्याय प्रथम उपक्रम आरम्भस्योपक्रम अपरपर्यायस्य प्रथमवृत्तिरूपस्य उपचारेण व्यापदिश्य तदारम्भ इति विशेषणं कृतः। तो प्रथम वृत्ति रूपस्य नहीं अनुबंध चतुष्टयं भवति किं संबंध अविधेय प्रयोजन अधिकारी संबंधाविधेय प्रयोजन अधिकारी इति अनुबंध चतुष्टयं किं पुरुषार्थ इति तदारंभ इति किं पुरुषार्थ तदारंभो हि अत्र किं पुरुषार्थः ये मूलं श्रीकंठी मूलं वर्तते तदारंभो यत्र किं पुरुषार्थः पुरुषार्थो हि निरुपाधिक प्रेम द्वेषास्पदयोः सुख दुःखयोः प्राप्तिरत्यन्त निर्वृत्तिर्वा कश्चेहादिकारी यस्यार्थित्वादिवो पूर्वार्धम् अपि ऊहनीयम् इहौपनिषदि मीमांसा समारभ्यते तो आरंभ प्रयोजन आरंभः किमर्थम् आरंभो हि अत्र किं पुरुषार्थः यद्वा आरंभो हि अत्र किं पुरुषार्थः यस्य प्रश्नवाचकं तु नास्ति किं पुरुषार्थः पुरुषार्थो हि निरुपाधिक प्रेम द्वेषास्पदयोः सुख दुःखयोः प्राप्तिः अत्यंत निवृत्तिर्वा अत्र किं भवति पुरुषार्थः प्रयोजनम् आरम्भः प्रयोजनं पुरुषार्थः कश्च इहाधिकारी यस्य अर्थित्वादयो धर्माः यस्य अर्थित्वादयो धर्माः अर्थित्वादयः अनेन सामर्थ्यम् अपि आदि इत्यनेन सामर्थ्यार्थित्वाभ्याम् एव अधिकारः भवति इहाधिकारी यस्य अर्थित्व सामर्थ्य अर्थित्वादयो धर्माः किमस्य विषयः विषयः किम् अभिधेयं किम् अभिधेयः विषय एव विधेयपर्यायः यत् प्रसिद्धम् अनतिप्रसिद्धं च सन्देहजालम् आरूढं वर्तते यत् प्रसिद्धम् अनतिप्रसिद्धं च सन्देहजालम् आरूढं वर्तते तद्भवति तद्भवति अत्र विषयः तो कस्यानन्तरम् अस्यारम्भः तत्र आनन्तर्यं पुनः मीमांस्यते कस्यानन्तरम् अस्यारम्भः ये मूलं पठित्वा श्रीकर्ण भाष्यं पठित्वा तदनन्तरं श्रीवारकमणि दीपिका यदि परिशील्यते तेन सुकरतया अधिगतिर्भविष्यति यस्य नियत प्रयोजकतया पूर्वभावित्वम् अवगम्यते इति श्रोत्रियजनमन शंका शूक समुन्मूलनाय सर्वज्ञशिखामणिना भगवता व्यासेन सम अवतारितमिदं सूत्रम् भगवता सर्वज्ञशिखामणि भगवता व्यासेन इत्यादिभिः वादिना यत् ये अनर्गलं प्रतिज्ञाप्यते प्रत्याक्षेप्यते यत् ग्रन्थारम्भः जन्माद्यस्य यथा इत्यस्मादेव स्यात् प्रथमस्य अथातो ब्रह्मजिज्ञासा इत्यत्र सूत्रस्य वैयर्थ्यं यत् आशंकितं तत् निरस्तम् शास्त्रस्य एव अनुबन्धचतुष्टयं तदारम्भस्य उपक्रमपर्यायस्य प्रथमवृत्तिरूपस्य उपचारेण व्यपदिश्य तदारम्भ इति विशेष्य निर्देशः तदारम्भो यत्र किं पुरुषार्थ इति किं प्रयोजनक इत्यर्थः अग्रे पठ्यताम् ननु विचारशास्त्रस्य नै शिवार्कमणि तत्र ननु विचारशास्त्रस्य विचारनिर्णयप्रयोजनमिति ननु विचारशास्त्रस्य
विचारनिर्णयः प्रयोजनम् इति प्रयोजनमिति प्रसिद्धेय। मीमांसा इति नामधेयस्य पूजितविचार इति मीमांसार्थः, मीमांसापदस्य अर्थः। तत्र विचारशास्त्रस्य विचारनिर्णयः एव प्रयोजनमिति प्रसिद्धं। किमर्थं पृच्छ्यते, किमत्र पृष्टव्यम् इत्याशङ्क्याः? पुरुषार्थो हीति मुख्य पुरुषार्थभूत सुख दुःख निवृत्त्यन्यतर पर्यवसायित्वेनैव विचार्य निर्णयस्य प्रयोजनत्वम् उपादनीयमिति भावः। स्पष्टं? मुख्य पुरुषार्थभूत सुख दुःख निवृत्त्यन्यतर मुख्य पुरुषार्थः मोक्षः। मोक्षश्च भवति सुख दुःख निवृत्ति अन्यतर पर्यवसायित्वेनैव निरुपाधिक प्रेम द्वेषास्पदयोः, प्रेम द्वेष निरतिशयानन्दस्य प्राप्तिः आत्यन्तिकी दुःखस्य आत्यन्तिकी निवृत्तिः यत् अन्यत्र शास्त्र अस्मदादिषु शंकरद्वैते यथा मन्यते मोक्षः, सर्वानर्थनिवृत्ति परमानंद प्राप्तिः यथा मन्यते तद्वद् इहापि अनुरूपम् एव प्रोक्तम्। विचार्य निर्णयस्य प्रयोजनत्वम् उपपादनीयम् इति भावः। समासोपात्तयोः अपि सुख दुःखयोर् बुद्ध्या निकृष्टयोर् यथा संख्यं प्राप्तेः अत्यंत निवृत्तेश्चान्वयः। सुख दुःख निवृत्तेरात्यन्तिकत्वं मिह स्वसमानाधिकरण दुःख समान काल रूपत्वं तु विवक्षितम्। भेषजादिना अत्र न विवक्षितं, भवतां पाठभेदः क्वचित् पाठभेदः वर्तते। न विवक्षितम् इति वर्तते अत्र। न विवक्षितं शोभनं समानकाल रूपं न विवक्षितं। भेषजादिना व्याध्यादि दुःख निवृत्तेः कालांतरे दुःख असमान कालत्वात् किंतु किंचित् जातीय दुःख निवृत्तेः कतिपय कालावच्छेदेन यत्तज्जातीय दुःख सामानाधिकरण्यं दुःख असामानाधिकरण्यं तात्कालिकोपशम रूपं तत्साधारण्यं विवक्षितम्। साचेदपार्था इति सांख्यकारिकायां प्रोक्तम्। दुःखत्रयाभिघातात् जिघासा तदवघातके हेतुः सचेत अपार्थः कतिपय कालावचि दुःख कंचित जातीय दुःख निवृत्ते। तत्र निरुपाधिक प्रेम द्वेषास्पदयोः सुख दुःखयोः इति यत् सुख दुःखयोः विशेषणं यत् प्रोक्तं तस्य मीमांसा अत्र क्रियते। निरुपाधिकत्वं भेषजादिना व्याध्यादि दुःख निवृत्तेः कालांतरे दुःख असमान कालत्वात्। असमान काले तस्य दुःखादि निवृत्तेः दुःख असमान कालत्वात्। दुःख असमान कालत्वात् एक भिन्ने काले व्याध्यादिना तस्य दुःखस्य निवृत्तिः आत्यन्तिकी निवृत्तिस्तु न भवति, पुनर्न भविष्यति इति नास्ति नियमः। एवं किन्तु किंचित् जातीय दुःख निवृत्तेः कतिपय कालावच्छेदेन यज्जातीय दुःख समानाधिकरण्यं तात्कालिकोपशम रूपं तत् साधारण्यं विवक्षितम्। ये साधारण्यं तात्कालिक उपशम रूपं तात्कालिक उपशम रूपं साधारण्यं। ततश्च सांसारिकं सुख दुःख निवृत्त्योर अन्यतर अस्य प्रयोजनम् उत संसार निवृत्ति रूप अपवर्ग काल भावित्वेन अभिमतम्। तत्र किंचित जातीय दुःख निवृत्ते कतिपय कालावच्छेदेन यत् तद्जातीय दुःख असामानाधिकरण्यं तात्कालिकोपशम रूपं तत् साधारण्यं विवक्षितम्। और ततश्च सांसारिकं सुख दुःख निवृत्त्योर अन्यतर तस्य प्रयोजनम् उक्तम्। सांसारिकं सुख दुःखादीनां
प्रयोजनम उत संसार निवृत्ति रूप अपवर्ग काल भावित्वेन अभिमतम्। तत्र आद्यः नाम सांसारिक सुख दुख निवृत्त्योर अन्यतरस्य प्रयोजनम् तत्र प्रमाणाभावात्। ये संसारे ये सांसारिकम सुख दुख निवृत्त्योर अन्यतरत् अस्य प्रयोजनम्। ये तेन सांसारिकम दुःखम शिरस्तोदादिकम तो न निवर्तते, मोक्षे निवर्तते वा। प्रयोजनम् उत सांसारिक निवृत्ति संसार निवृत्ति रूप अपवर्ग काल भावित्वेन अभिमतम्। आद्यः नहि तत्र प्रमाणाभावात्। तत्र कश्चित् प्रमाणः नास्ति, प्रमाणश्च दुःखमेव नास्ति इति सिद्धान्तबिन्दु। तत्र गौडब्रह्मानन्द सरस्वती मते ये एकाग्र शमदमादि अन्विताः एकाग्र चित्तवृत्ताकाः सन्ति तेषां दुःखमेव दुःखत्वेन गणनीयत्वात्। तेषां तेभ्यः यद् दुःखं मन्यते तस्य दुःखं भवति, तस्य निवृत्तिः भवति ज्ञानेन। ये बालकस्य कन्दुक क्रीडनादि यत् बालकः रुदति तस्य दुःखस्य निवृत्तिः ज्ञानेन न भवति। न द्वितीयः अनादि संसारस्य निवर्तयितुम् अशक्यत्वात् इति भावः। यदि सांसारिक दुःखस्य इति चेत् तत्र प्रमाणं नास्ति। संसारस्य एव निवर्तयितुम् अशक्यत्वात्। संसारः अनादिमत् वर्तते, तस्य निवर्तन तस्यापि निवृत्तिः न संभवति। तत्र प्रमाणाभावात्। यापि ये उच्छेद पदार्थं सम्यक् न जानन्ति, उच्छेद पदार्थं यैः सम्यक् न अधीतं तेषां मते एकः अपि मुक्तः पूर्णस्य संसारस्य उच्छेदः कथं न भवति इति आशंका भवति। संसारस्य निवर्तयितुम् एकस्य संसारः निवर्तितुं सर्वेषां कृते निवर्तते। कश्च इति कश्च इहाधिकारी एतावता पुरुषार्थः प्रयोजनम्। अधिकारी कः? अर्थी समर्थो विद्वान् शास्त्रैरपर्युदस्तो वैदिक कर्मण्यधिकारी अर्थित्वादयो गुणास्तावद् वाच्या। अर्थी समर्थो विद्वान् शास्त्रैः अपरियुदस्तः वैदिक कर्मणि कः अधिकारी? अर्थी स्यात्। अर्थात अर्थित्वं तत्र हेतुः, अधिकारी सामर्थ्यम हेतुः और वैदुष्यम शास्त्रैर अपरियुदस्तः। शास्त्रतः येषाम् अधिकारः नास्ति। शास्त्रवचोभिः ये कर्मसु अनधिकृताः क्लीवा काणा खञ्जाः क्लीवाः व्रात्याः ये येषां केषाञ्चित् शास्त्रेण येषाम् अधिकारः निरस्तम् न निरस्तम् अपर्युदस्तः ते वैदिकेषु कर्मसु अधिकृताः। मीमांसकानां मतम् एतत्। अर्थित्वादयो गुणास्तावद् वाच्याः। न तावदेव अत्र अधिकारी विशेषणं किन्तु नित्यवस्तु विवेकादिकम् अपि इत्यभिमतं तन्न संगच्छति। अत्र स्मदादीनां मतम्। अस्मिन् भाष्ये केचन अंशाः शिवार्गमणिदीपिकायामपि परमततया अध्येय। न तावदेव अत्र अधिकारी विशेषणं किन्तु नित्यानित्यवस्तु विवेकादिकम् अपि इत्यभिमतं तन्न संगच्छति। नित्यानित्यवस्तु विवेकः अर्थात् विवेक वैराग्यादिषु समाधिषु सतसु धर्म जिज्ञासायाः पूर्वं पश्चात्य ब्रह्म जिज्ञासितुं शक्यते इति अस्मदादीनां मतं। तन्न संगच्छते। कथम्? अक्षय्यादिवाक्यैः। अक्षय्यं हवै चातुर्मास्य सुकृतं चातुर्मास्यादिनः सुकृतं भवति। अक्षय्यादिवाक्यैः कर्मफलानामपि नित्यत्वावगत्या तद्विवेकासंभवाद् इति भावः।
अक्षय्यम हवै चातुर्मास्याजिनः सुकृतं भवति अक्षय्यादिवाक्येभ्यः तत्र नानावत्यत्वावगत्या तद्विवेकासंभवात् इति भावः। अधिकारी निरूपणे यत् अर्थित्वादि मीमांसक मतम् एव अर्थित्व सामर्थ्यार्थित्वाभ्याम् एव अधिकारः अत्र निरूपितम्। यत्र शमदिमादिषु सत्सु यद्वा वेदा स्वाध्यायानन्तर्यं तु सामान्यं विद्यापि वर्तते, किन्तु अत्र विवेकासंभवात् इति भावः। अक्षय्यादिवाक्ये कर्मफलानाम् अपि नित्यत्वावगत्या कर्मस्य फलं यतोहि कर्म अक्षयमस्तु कृपणाफल हेतव यद् गीतासु प्रोक्तं बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः यथा प्रोक्तं भगवता गीतासु, तेन कर्मफलम् अक्षय्यं हवै चातुर्मास्याजिनं याजिनां सुकृतं भवति यद्वा अपाम सोमवृता भुवं यद्वा संपातादि आहुतिः इत्यादि कैश्चित् वेदवाक्येभ्यः कर्मणां फलं नित्यम् अपि स्वीकृतं यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरम्। अग्रे अस्ति तत्सुखम् तदपर्गे संग्रहश्लोकः वर्तते, भवता क्वचित् अधीतं न वा? यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरम् किमस्य इति यत् सामान्यतः प्रसिद्धं विशिष्या प्रसिद्धं च संदेहयोग्यं भवति स एव विषयः। अच्छा, अधिकारी मीमांसितः और किमस्य विषयः किं प्रयोजनम्? यत् प्रसिद्धम् अनतिप्रसिद्धं च संदेहजालं जालसमारूढं वर्तते। यत् प्रसिद्धम् अनतिप्रसिद्धं क्वचित् प्रसिद्धं भवति, सामान्य प्रसिद्धं विशिष्य अप्रसिद्धम् संदेहजालं समारूढं वर्तते। यत्र संदेहानाः यत्र संशयः भवति तत्रैव मीमांसा क्रियते। तदनन्तरं तस्य भवति विषयः प्रयोजनं, विषयः अभिधेयं संदेहयोग्यं भवति स एव विषयः। सामान्यतः प्रसिद्धं विशिष्य अप्रसिद्धं च संदेहयोग्यं भवति स एव विषयः। ततश्च यदि अयमात्मा ब्रह्मेत्यादि श्रुत्यनुसारेण अहमित्यनुभूय मानो जीव इति ब्रह्मेति मतं तदाति प्रसिद्धत्वान् न तस्य विषयत्वम्। यदि यन्मनसा न मनुत इत्यादि श्रुत्यनुसारेण वाङ्मनसातीतं ब्रह्मेति मतं तदा अत्यन्त अप्रसिद्धस्य विषयत्वम् इति भावः, न तस्य विषयत्वम् इति भावः। न तस्य विषयत्वं प्रसिद्धत्वम् अतिप्रसिद्धम् अयमात्मा इति महावाक्यम् अत्र प्रस्तुतम्। उदाहरणं यन्मनसा न मनुते येनाहुर्मनोमतम् इति केनोपनिषत् श्रुतिः प्रसिद्धम् तत्र जनेभ्यः न ज्ञायते। सर्वो जनाः मनसा एव यत्किमपि मनुते तमेव जानाति। यन्मनसा न मनुते येनाहुर्मनोमतं तत् अत्यन्त अप्रसिद्धम्। वाङ्मनसातीतं ब्रह्म न तत्र वाक् गच्छति न मनो न विद्मो न विजानीमो इत्यादि साधारण बोधगम्यः विषयः न भवति। अयमात्मा इत्यत्र तु जीव एव ब्रह्म इति मते अतिप्रसिद्धत्वात् यत् न कस्यापि प्रत्ययः अहं नास्मि इति न कस्यापि प्रत्ययः भवति। मम मुखे जिह्वा नास्ति इत्यादिवत् भविष्यति। एवं अत्यंत प्रसिद्धत्वात् न तस्य विषयत्वम् इति भाव उभयथापि प्रसिद्धत्वेपि विशिष्य अप्रसिद्धत्वेपि यत् संदेहजालं समारूढं तद्भवति विषयः।
अभिधेय अभिधेयं संबंध अभिधेय प्रयोजनम् ये अनुबंध चतुष्टयस्य अत्र मीमांसा भवति। ननु यतो हि सगुण ब्रह्म विचार परत्वात् एव अस्य शास्त्रस्य अस्य श्रीकंठ भाष्यस्य शिवार्गमणि दीपिकायाः प्रयोजनं तत् अस्य ग्रन्थस्य एषः वर्तते सगुण ब्रह्म प्रतिपादकत्वं। तत्र अनन्तर्येऽपि समाधीनाम् और कर्मफल विवेक वैराग्य इत्यादीनां फलभोग विरागः नित्यानित्य वस्तु विवेकः इत्यादीनाम् आनन्तर्यम् अत्र न स्वीकृतम्, किन्तु कृष्ण वेदाध्ययनानन्तरम् एव साङ्गवेदाध्ययनम् एव ब्रह्मजिज्ञासायाः अनन्तरम् अस्माकम् आचार्यैः अपि एवं उक्तं स्वाध्यायानन्तर्यं तु सामान्यं तु इत्यनेन स्वाध्यायमन्तरेणैव केवलं येषां मते विवेक वैराग्य समाधिषु सत्सु एव ब्रह्ममीमांसायां प्रवृत्तिर्भवति ते सर्वे निराकृष्टाः। ननु अनुबंध चतुष्टया आक्षेप प्रस्तावे प्रयोजनाधिकारी विशेष्य विषयेषु अनुपन्नत्व अभिप्राय गर्भगतया पृष्ठेषु अनेन प्रयोजनेन विषयेण वास्य शास्त्रस्य तत्संबन्ध इति संबंधे प्रष्टव्ये पूर्ववृत्त विशेष प्रश्नोत्तर न संगच्छते। संबंधे प्रयोजने यत्र कश्चित् बाधा समायाति प्रयोजने कथं बाधा समायाति विषय अभिधेय अभिधेय प्रयोजनयोः कश्चित् वैषम्यं भवति। वादिना एवं प्रत्याक्षेप्यते। वादी पृच्छति अनुबंध चतुष्टया आक्षेप प्रस्तावे प्रयोजन अधिकारी विषयेषु अनुपन्नत्वात् अनुपपन्नत्वाभिप्राय गर्भतया पृष्ठत्वेन प्रयोजनेन विषयेण वा अस्य शास्त्रस्य कः सम्बन्धः। अस्य शास्त्रस्य यत् प्रयोजनं भवता प्रोक्तं सर्वादौ ये सुख दुःखयोः प्राप्तिरत्यन्त निवृत्तिः तेन प्रयोजनेन विषयेण वा विषयः अभिधेयः अत्यंत प्रसिद्धम् अनति प्रसिद्धं संदेहजालम् आरूढं यद् वर्तते तत् प्रयोजन तत् विषयः अभिधेयम् अत्यंत किं सामान्यतः प्रसिद्धं विशिष्या प्रसिद्धं च भवति स एव विषयः। यदि नास्ति संदेहः तर्हि किमर्थं ग्रन्थारम्भः। विषयेण वा अस्य शास्त्रस्य कः सम्बन्धः इति सम्बन्धे पृष्टव्ये पूर्ववृत्ति विशेष प्रश्नो अत्र न संगच्छते। अत्र पूर्ववृत्त विशेषः यः प्रश्नः तत्र न संगच्छति संगतं नास्ति सम्यं समायाति। किंच पूर्ववृत्तम अधिकारी विशेषणम् इत्यग्रे भाष्यकार इव वक्ष्यति अग्रे वक्ष्यति यस्य संपत्तिरिहाधिकारी विशेषणतया ब्रह्म विचारस्य साधनं तत्पूर्वभावी इति विज्ञायत इहापि स एव अर्थः संगृह्य दर्शितः। इति अग्रे यद् वक्ष्यमाणं यद् भवति तत् पूर्वम् एव अनेन उपन्यस्तं। किंच पूर्ववृत्तम् अधिकारी विशेषणम् इति अग्रे भाष्यकार एव वक्ष्यति। कश्चात्र अधिकारी अधिकारी विषये सामर्थ्य अस्तित्वादिभिः अधिकारः यत् पुरा साधितम् अग्रे वक्ष्यति यस्य संपत्ति इहाधिकारी विशेषणतया अधिकारी विशेषणतया यस्य संपत्तिः क्षमादि संपत्तिः ब्रह्म विचारस्य साधनं तत्पूर्वभावी इति विज्ञायते। इहापि स एव अर्थ संगृह्य दर्शितः यस्य नियत प्रयोजकतया पूर्वभावित्वम् अवगम्यत इति। ततश्च अधिकारी विशेषण विशेष प्रश्नोऽयम् अधिकारी प्रश्न एव अंतर्गत इति न पृथक् कर्तव्यः। समाधानं कृतम्। अस्य प्रयोजन शास्त्रेण प्रयोजनेन विषयेण वा शास्त्रस्य कः सम्बन्धः इहापि स एव अर्थः संगृह्य
दर्शितः यस्य नियतप्रयोजकतया पूर्वभावित्वम् अवगम्यत। ततश्च अधिकारी विशेषण विशेष प्रश्नोऽयम् अधिकारी प्रश्न एवन्तर्गत इति न पृथक् कर्तव्यः। अधिकारी विशेषण विशेष प्रश्नः अधिकारी प्रश्न एव अंतर्भूतम्। पृथक् पृथक् अस्य मीमांसा न स्यात्। रामसाई महाभागा स्वामिपद प्रणमन्त्री कोटसा प्रणामः स्वामिपद। या भवतां दर्शनं नाभूत्। अन्य स्वामिपद तद् नेट् इत्यस्य विच्छित्तिः आसीत्, तद् कष्टम् अभूत्, तदा अद्य जाता स्वामिपद। यदि यदि तत्र मिलति श्रीकंठ शिवार्कमुनि दीपिका श्रीकंठभाष्यं ब्रह्मसूत्रस्य जी जी अस्य चतुस्सूत्र्याः विचारः प्रवृत्तम्। श्रीकंठ इति भाष्यं वा? आम्, श्रीकंठभाष्यं तस्योपरि शिवार्कमुनि दीपिका वर्तते, अप्पय्य दीक्षित महाभागानां। अच्छा अच्छा अच्छा। तस्य विचारः वर्तते। योगतन्त्रागम इति आचार्यपरीक्षायाः पाठ्यक्रमे वर्तते। अच्छा, तमनुसृत्य अस्माभिः अध्ययनं क्रियते। तब तो न मिले से, परंतु हम नेट माध्यमेन प्रयति से स्वामिपद इमेव प्रेषयिष्यन्ति। हाँ सतीश महोदय ईशा नहीं, कृष्णन महाभागाः। हाँ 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 भवतां पीडीएफ इति नामधेयाः कृष्णन जी। हाँ हाँ पीडीएफ सर्वेषां कृते प्रेषणीयम्। यतो पुरतः ये ग्रन्थाः अस्मिन् ग्रन्थहस्तेनैव सम्यक् बोधगम्याः, तथैव जी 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 ग्रन्थं विना अस्य बहु दुरूहः वर्तते। जी जी स्वामिपद। अत एव हि अपि च विषयप्रयोजनादिशास्त्र आदिमत शास्त्रारंभे पूर्ववृत्तविशेषो नापेक्षितः। शास्त्रारंभे विषयप्रयोजनादिमत, तत्र मत विषयप्रयोजन आदि इत्यनेन सम्बन्धाविधेययो अभिग्रहणं भवति। अविधेयः विषयः अधिकारी, प्रयोजनं विषयः अधिकारी विशेषण विशेष अच्छा प्रयोजनादिमत शास्त्रारंभे पूर्ववृत्त विशेषो नापेक्षितः। अतएव हि अथ योगानुशासनम् अथ शब्दानुशासनम् प्रमाण प्रमेय इत्यादि शास्त्रारंभेषु पूर्ववृत्त प्रदर्शनं न दृश्यते। अत्रापि यथातो धर्मं व्याख्यास्यामः इति काणाद सूत्रे, अत्र वैशेषिक सूत्रे शिष्य प्रश्नः पूर्ववृत्तो अथ शब्देन प्रदर्श्यते। अथ सूत्रेण कणाद सूत्रे शिष्य प्रश्नः शिष्येन पृच्छ्यते। तदनन्तरम् अथातो धर्म अतः धर्मं व्याख्यास्यामः इति कणाद सूत्रे शिष्य प्रश्नः पूर्ववृत्त दर्शनं न दृश्यते। तद्वद् अथ योगानुशासनेऽपि शिष्येन किमपि पुरा न पृष्टम्। अथातो धर्म जिज्ञासा इत्यत्रापि न पृष्टम्। अथा ब्रह्म जिज्ञासा अथातो ब्रह्म जिज्ञासा इहापि किमपि न पृष्टम्। तद्वत् पूर्ववृत्त विशेषः न अपेक्षितः। यदि विषय प्रयोजनादि यस्य शास्त्रस्य आरंभे अनुबन्धाः सन्ति, अनुबन्ध चतुष्टये सति पूर्ववृत्त विशेषः न अपेक्षितः। अनुबन्ध चतुष्टयम् एव पूर्ववृत्तम् इति वा अस्य। तत्रापि यत्रापि अथातो धर्मं व्याख्यास्यामः इति कणाद सूत्रे व्याख्यातम् इति व्याख्यातं, तत्रापि तन्निरर्थकम् एव। तत्रापि तत्र शिष्य प्रश्नः भवति अथातो धर्मं व्याख्यास्यामः, तो तत्र पूर्ववृत्ते यत् अथ शब्देन यत् प्रदर्श्यते तत् निरर्थकम् एव। शिष्यः पृच्छेत् न वा पृच्छेत्, अथ इति शब्दस्य पूर्ववृत्तं तत्रापि न अपेक्षते। यतो हि कणाद वैशेषिकशास्त्रम् अपि अनुबन्ध चतुष्टये पूर्वम् एव भवति। अनुबन्ध चतुष्टये किमासीत्, पूर्ववृत्तम् अपेक्षितं, पूर्ववृत्तम् अत्र न अपेक्षितम्।
कणादिषु शास्त्रेषु शिष्टप्रश्नेन प्रवृत्तेऽपि शास्त्रप्रयोजनम् इति चेत् तत्रापि शिष्यप्रश्नम् इति पूर्ववृत्तं निरर्थकम्। शिष्यप्रश्नेन प्रवृत्तेऽपि शास्त्रे विषयप्रयोजनाद्यभावे श्रोतॄणां प्रवृत्त्यसम्भवात्। यत्र शिष्येन पृष्टः गुरुणा प्रत्युत्तरं दत्तं शिष्याधिकारी गुरोः विज्ञापयति अविधेय तत्र संशयादि सन्देहजालादि निरसनं गुरोर्व्यापारः यः शास्त्रे अध्येता तस्य का गतिः स्यात्। यदि तत्सदभावे शिष्यप्रश्नेन प्रवृत्तेऽपि प्रवृत्तेऽपि शास्त्रे विषयप्रयोजनार्थीणां प्रवृत्त्यसम्भवात्। केनोपनिषत् तत्र वर्तते केनेषितं पतिति प्रेषितं मनः येन प्राणः प्रथमः प्रैति युक्तः। एतत् शिष्यप्रश्नमेव तत् भवति। केनेषितं पतिति प्रेषितं मनः तत्र गुरुशिष्यादि संवादरूपेण तत्र उपक्रमः भवति। किन्तु अत्र कणादप्रश्ने अथातो तत् केनचित् व्याख्यात्रिणा अस्य वैशेषिकसूत्राणामुपरि कस्य भवति अन्नभट्टस्य टीका वर्तते। तद् अथातो धर्मव्याख्यास्यामः इति शिष्येन पृष्टः यत् तत्र कश्चित् प्रयोजनं न पृष्टः कस्यचित् ब्रूयात् न चान्येन पृच्छतः इति मर्यादां पुरस्कृत्य तत्र शिष्यप्रश्नस्य पूर्ववृत्तम् इति भवति तच्च क्षोधक्षमः। अस्याभावेऽपि श्रोतॄणां प्रवृत्त्यसम्भवात् तत् सद्भावे तमन्तरेण प्रवृत्तेऽपि शास्त्रे तेषां प्रवृत्तिसम्भवात्। प्रवृत्तेऽपि विषयप्रयोजनादि अभावेऽपि तत्र अनुभवे यद् शिष्येन यत् पृष्टं गुरुणा उत्तरितम् अनुबन्धस्य तत्र किं प्रयोजनम् अनुबन्धचतुष्टयस्य। तो तद्विपरीतेन यत्र अनुबन्धचतुष्टयं भवति तत्र कश्चित् पृच्छेत् न वा पृच्छेत् तत्र विषयप्रयोजनसम्बन्धाविधेय फल इत्यादिषु अनुबन्धचतुष्टये सति तत्र प्रवृत्तिः सम्भवति। अत एव अस्मिन् शास्त्रे पूर्ववृत्तं नापि स्यात् इति एतावता मीमांसितम्। तस्मात् पूर्ववृत्तप्रश्नोऽयम् असङ्गतः इति चेत् उच्यते। पूर्ववृत्तप्रश्नोऽयम् असङ्गतः इति चेत् उच्यते शास्त्रस्य विषयप्रयोजनाभ्यां सम्बन्धो न पृथक् प्रतिपाद्यः। अस्य अयं विषय इत्युक्ते तेन प्रतिपाद्य प्रतिपादकभावसम्बन्धः इति अस्य इदं प्रयोजनम् इत्युक्ते तेन कार्यकारणभावसम्बन्ध इति च तदैव अवगन्तुं शक्यत्वात्। तत् नाम शास्त्रतः एव शास्त्र एव सर्वं वर्तते। तर्हि एव अनेन भाष्ये अपि यत् लिखितं तद् भाष्यकारमतं पूर्वमेव उपस्थापितम्। विषयत्वप्रयोजनत्व अनुभवाच इति च अग्रे पठ्यतां। तत्तत् सम्बन्धानुपपत्तिशङ्का तु विषयत्वप्रयोजनत्वात् अनुपपत्तिशङ्कारूपैव पर्ययति न च विषय एव अनन्यलब्धत्वाकारो विषयत्वरूप आरीप्सितशास्त्रेण शक्यप्रतिपादनत्वं सम्बन्ध इति अवान्तरभेदः कल्पनीयः। विषये अविधेये अनन्यलभ्यत्वाकारः विषयत्वरूप यत् अन्येभ्यः केनापि शास्त्रान्तरेभ्यः उपायान्तरेभ्यः यत् अधिगन्तुं न शक्यते तद् विषयत्वरूप यत् प्रारीप्सितशास्त्रेण यस् शास्त्रस्य आरम्भः अपेक्षते आरम्भ यस्य प्रारीप्सितस्य शास्त्रेण
शक्य प्रतिपादनत्वं संबंध इति अवान्तरभेदः न कल्पनीयः। अत्र कल्पनीयः न इति पूर्वं न च विषय एव अनन्यलभ्यत्वाकारो विषयत्वरूप आरीप्सितशास्त्रेण शक्यप्रतिपादनत्वं संबंध इति अवान्तरभेदः कल्पनीयः नया अन्तिमः अवान्तरभेदः इति निषिध्यते। अवान्तरभेदः न कल्पनीयः इति भावः। शक्यप्रतिपादनत्व यदि कश्चित् एवं पूर्वे यद् अनुपपत्तिशङ्का विषयत्वप्रयोजनत्व अनुपपत्तिशङ्का रूपैव यत् पर्यवस्यति तत्र कार्यकारणभावसम्बन्धः विषये कार्यकारणभावसम्बन्धः एवमपि शक्यते। यदि ग्रन्थः अस्माभिः यः ग्रन्थः आरब्धः तस्य प्रतिपाद्यः तस्य अभिधेयः विषयः शास्त्रान्तरेभ्यः अधिगन्तुं न शक्यते। शास्त्रान्तरेभ्यः नाम तत्र ज्ञातज्ञापकत्वात् शास्त्रस्य एकस्य शास्त्र नैकानां शास्त्राणि यदि एक एव ज्ञातज्ञापकः अज्ञातज्ञापकत्वं स्यात् एकस्यैव ज्ञातस्य बहूनां शास्त्राणां ज्ञापकत्वे सति तत्र किं तत्रापि अवान्तरभेद तत्र विषय संबंधः कार्यकारणभावसम्बन्धः प्रयोजने कार्यकारणभावसम्बन्धः तत्र न कल्पनीयः विसंगतं स्यात्। स्पष्टं जातं न वा? शक्यप्रतिपादनत्व विशिष्टस्य एव अनन्यलभ्यत्वरूपस्य विषयरूपत्वात् यो शक्यप्रतिपादनत्व विशिष्टयः शास्त्रं भवति तस्य अनन्यलभ्यत्व विषयत्वरूपं तु अंजसैव सिद्ध्यति। अत एव यत् प्रसिद्धम् अनतिप्रसिद्धं च संदेहयोग्यं तद्विषय इति प्रागुक्तम्। यत् प्रसिद्धम् अनतिप्रसिद्धं च प्रसिद्धम् अपि तत् प्रसिद्धम् अपि विषयः अनतिप्रसिद्धं किन्तु संदेहयोग्यत्वं तत्र सामान्यं प्रसिद्धेपि अप्रसिद्धेपि तद्विषय इति प्रागुक्तम्। अत्र हि सामान्यतः प्रसिद्ध्या शक्यप्रतिपादनत्वं विशिष्य अप्रसिद्ध्या अनन्यलभ्यत्वं च उपनीयते। सामान्यतः प्रसिद्ध्या शक्यप्रतिपादनत्वं यथा अयमात्मा इत्यादि वाक्ये विशिष्य प्रसिद्ध्यानन्यलभ्यत्वं येनाहुर्मनोमतम् इत्यादि अप्रसिद्ध अनन्यलभ्यत्वं च उपनीयते। उभयोः अत्र ग्रहणं भवति। तत च अत एव अनन्यत्र भावो विषयशब्दार्थ इति वदन्तो यथा मत्स्यानाम् उदकं विषय इति च तत्र उदाहरन्तः शाब्दिकाः अपि अनन्यत्र भावो विषयशब्दार्थः अनन्यत्र भावः इति वदन्तो यथा मत्स्यानाम् उदकं विषय इति तत्र उदाहरन्तः शाब्दिका अपि उदाहरन्तः ये सप्तम्याश्च अर्थं मन्यते इति च पाठः। अपि छन्दो ब्राह्मणानि च तद्विषयाणि इत्यादि सूत्रगत विषयशब्दस्य गुरौ वसति इत्यादि विषयसप्तम्याश्च तमेव अर्थं मन्यते के शाब्दिकाः। अनन्यत्र भावो विषयशब्दार्थः इति व्युपसर्गात् श्रियबन्धन इति धातोः ऐरच् इति अजन्तो विषयशब्दः। विशिष्य अप्रसिद्ध विषयः किमस्य विषयः इति तत्र विषय इति पदेन शाब्दिकाः किं स्वीकुर्वन्ति? रामसलाही जी गता वर्तते तेभ्यः सम्यक् ज्ञायते। छन्दो ब्राह्मणानि च तद्विषयाणि मत्स्यानाम् उदकं विषय सूत्रगता। ये प्राचीनेषु प्राचीन संस्कृत अनुवादे हिन्द्यां
विषय विषय इति तन्मध्ये सप्तम्याः प्राचीन हिंदी भाषायामपि विषय विषय इत्यस्य सप्तमी निर्देशः भवति स्म। इदानीं सा भाषा इदानीं क्वापि न लभ्यते, किन्तु लोक प्राकृत अपभ्रंशेऽपि तद्विषये नाम तस्य तत्र विषयत्वं नास्ति, दृश्यत्वादिभिः तत्र विषयत्वं नाभिप्रेतं। विषये नाम तस्मिन् विषयत्वं नाम तस्मिन् विषये तत्र वैयाकरणाः शाब्दिकापि एवं सूत्रगत विषय शब्द गुरौ वसति इत्यादि विषय सप्तम्याश्च तमेव अर्थं मन्यन्ते। विपसर्गात् शीयबन्धने ये शीयबन्धने इति धातो ऐरच् इति अजन्तो विषय शब्दः सामान्यतः प्रसिद्धो अर्थो विशेषेण अवसीयते प्रतिपाद्यतया बध्यता इति कर्मणि व्युत्पत्त्या यस्तत्र भवति अन्यत्र न भवति तथा भूते शास्त्र प्रतिपाद्ये निविशते उदकादिषु तु विशेषेण अवसीयते स्वयमेव अन्येन वा बध्यते तस्मिन् नित्य अधिकरण व्युत्पत्त्या यत्र किंचित् भवत्यन्यत्र न भवति तथा भूतेऽधिकरणे निविशत इति विशेषः। कस्यानन्तरं मूलं निकण्ठभाष्यं एतावता सन्देहजालं समारूढं वर्तते इति विषयः नाम अविधेयः कस्यानन्तरं वस्यारम्भः यस्य नियतप्रयोजकतया पूर्वभावित्वम् अवगम्यते। इदानीम् आनन्तर्यम् इति श्रोत्रिजन मनः शंकाशूक समुन्मूलनाय श्रोत्रीणां ग्रंथादि अध्येतॄणां येषां मनसि यत् शंकाशूकं भवति, शंकाशूकः ये शूकः भवति कश्चित् ये तीक्ष्ण तत्र धान्यादौ शूक निवार शूकवत्तन्वी तत्र शंकारूप शूकं यद् भवति श्रोत्रीणां मनसि यत् तस्य अनन्तरम् अस्य ग्रन्थस्य आरम्भः इति या शंका स्यात् तस्य उन्मूलनाय सर्वज्ञशिखामणिना भगवता व्यासेन समवतारितमिदं सूत्रम्। सर्वज्ञशिखामणि भगवता व्यासः इत्यनेन प्रथमसूत्रस्य यत् सूत्रवैयर्थ्यं वादिना आशंकितं तद् निराकृतम्। अथातो ब्रह्मजिज्ञासा इति इदम् एकमधिकरणम्। अत्र जिज्ञासाधिकरणे एकमेव तत्र भवति विषय संशय पूर्वपक्ष सिद्धांत निर्णय संगतीनाम् आधारत्वम् याधिकरणत्वम्। विषयो विषयश्चैव पक्षः पूर्वोत्तरस्तथा आक्षेपश्च समाधानम् अधिकरणम् इति इरितम्। अधिकरणस्य परिभाषा ज्ञायते भवतः? अधिकरणं विषयो विषयश्चैव। एकः सकारः विषयः, अपरः ये किं तालव्यः सकारः। विषयो विषयश्चैव विषयश्चैव किंचित् अधिकरणं विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरम् निर्णयश्चेति पंचांगं शास्त्रेऽधिकरणं स्मृतम्। विषय संशय द्वितीयः पूर्वपक्ष सिद्धांत निर्णय संगतीनाम् आधारत्वम्। अधिकरणम् आदौ किंचित् भाष्यम् अधीत्य तदनन्तरं शिवार्गमणि दीपिका पठ्यते। अधिकरणत्वम् अत्र अधशब्दो अयमानन्तार्थः आनन्तर्यार्थः न तु योगानुशासनम् इत्यादौ
इव अधिकारार्थ अधिकारो हि प्रारंभः न खलु कर्मज्ञानेच्छा कर्तव्यत्वेन प्रारंभ योग्या भवति सा किल विषय रामणीयक मात्र संभाव्य संभाव्या ओंकारश्चाथ शब्दश्च ओंकारश्चात शब्दश्च द्वावेदो ब्रह्मणा पुरा कंठं भित्त्वा विनिर्यातो तस्मान् मांगलिका उभौ उभौ इति स्मृतेर अयमथ शब्दो मंगलार्थो न वर्णनीयः यथा ये श्रुत्या मंगल प्रयोजनकं भवति शंखध्वन्यादिवत् तदत्र जिज्ञासायां मंगलस्य अन्वयासंभवात् तत्र न स्वीकृतं श्रीकंठाचार्येण शास्त्रारंभे शिष्टाचार परिपालनार्थं मंगलाचरणं तु वर्णध्वनिमात्रेण कल्प्यते न च पक्षान्तर परिग्रहार्थः पूर्वम् एकस्य अनुक्ततया तत्प्रसंगासंभवात् न च भोजनगमनादिवद् अनियतं यत्किंचित् पूर्ववृत्तम् अपेक्षया अयमथ शब्दप्रयोगः नियत सामग्रीभूतस्य कस्यचिदत्र विवक्षितत्वात् यस्य सम्पत्तिरिहाधिकारी विशेषणतया ब्रह्मविचारस्य साधनं तत्पूर्वभावी इति विज्ञायते अथाष्टवर्षत्वादि युक्त ब्राह्मणान् उपनयीत गर्भादष्टमे अष्टवर्षं ब्राह्मणम् उपनयीत तमध्यापयीत। अच्छा इदानीमस्य को आसीत् भाष्यं शिवार्गमणिः अत्र अथ शब्दोऽयम् आनन्तार्य अथातो ब्रह्मजिज्ञासा इति शिवार्कमणिटीकायां तत्र निविशित इति विशेषः तत्र पर्यन्तं सोपसर्गस्य धातोः अनन्यत्र भावोर्थ इत्युभयत्रापि समानमेव तथा च पूर्ववृत्तेन कारणेन सह शास्त्रसम्पादनीयस्य विचारस्य यः कार्यतया सम्बन्धः स एव अनुबन्धचतुष्टयान्तर्गतः सम्बन्धः पूर्ववृत्तस्य अधिकारी विशेषण ये सम्बन्धः पूर्ववृत्तेन करणेन सह शास्त्रसम्पादनीयस्य विचारस्य यः कार्यतया सम्बन्धः अत्र पुरा यत्र कार्यकारणभावः यत् पुरा प्रोक्तं कार्यकारणभावसम्बन्धः इति च तदेव अवगन्तुं शक्यत्वात् तत् अत्र एकं पुनरावृत्तं कारणेन सह शास्त्रसम्पादनीयस्य विचारस्य यः कार्यतया सम्बन्धः स एव अनुबन्धचतुष्टयान्तर्गतः सम्बन्धः पूर्ववृत्तस्य अधिकारिविशेषणत्वेपि यत् तदानीन्तन अनुष्ठानसम्पाद्यम् अधिकारिविशेषणं तस्य गोवलीवर्धन्यायेन पृथक्करणं युक्तं गोवलीवर्धन्यायः भवति न्यायशास्त्रमपि गोवलीवर्धन्यायः भवति वाहगोदोहनं व्याप्य एव तिष्ठति गो एव बलिवर्धः यदि दुह्यते तर्हि गो यदि वाह तस्य उपरि भारादिकं यदि निष्ठते तर्हि बलिवर्धः यद्यपि तत्पूर्ववृत्तस्य अधिकारिविशेषणत्वेपि यत् तदानीन्तनानुष्ठानसम्पाद्यम् अधिकारिविशेषणं तदानीन्तन पूर्ववृत्तस्य अधिकारी तत्र अधिकारी इत्यादि यद् विशेषणं भवति तत्र गोबलीवर्धन्यायेन तस्य पृथक्करणं युक्तं यद्यपि तत्पूर्ववृत्तं सार्वत्रिकं न भवति तथापि यत्रास्ति तत्रैव शास्त्रे अनुबन्धचतुष्टयम् अन्यत्रानुबन्धत्रयमस्तु किं हीयते ये वादिना आशंक्यते तस्मिन् ये अनुबन्धचतुष्टयान्तर्गतः सम्बन्ध एव अत्र कार्यतया सम्बन्धः शास्त्रसम्पादनीय विचारस्य यः कार्यतया सम्बन्धः स एव अनुबन्धचतुष्टयतया सम्बन्धः
तो यदि तो ईदृशः सम्बन्धः मापि महाभूत् अनुबन्धचतुष्टय इति स्थाने अनुबन्धत्रयम् एव अस्ति तेन कर्माणि शास्त्रे अनुबन्धचतुष्टयम् अन्यत्र अनुबन्धत्रयम् अस्ति शास्त्रव्यतिरिक्ते अनुबन्धत्रयम् अस्ति शास्त्रे अनुबन्धचतुष्टयम् अस्ति तर्हि पूर्ववृत्ताभावेन शास्त्रार्थापेक्षा कथम् इति चेत् कर्म विचारं पुनः वादिना पुनः प्रत्याक्षिप्यते यत् पूर्ववृत्तम् अत्र नितराम् अपेक्षते नो चेत् शास्त्रारम्भः न भविष्यति। यदि एवम् आशंका स्यात् तर्हि अस्य समाधानं क्रियते कर्मविचारं पूर्ववृत्तम् अपेक्ष्य अस्य शास्त्रस्य आरम्भः सिद्धान्तिनो अभिमतम्। पूर्व ये मन्ये अत्र तत्रैव शास्त्रे अनुबन्धचतुष्टयम् अन्यत्र अनुबन्धत्रयम् अस्ति तत्र शास्त्रे नाम कर्ममीमांसायां कर्ममीमांसायाम् अनुबन्धचतुष्टयं स्यात् तत्र अनुबन्धत्रयम् एव तावत् स्यात्। अधिकारी विशेषणं तत्र गोबलिवर्धन्यायेन पृथक्करणं युक्तम्। कर्मविचार पूर्ववृत्तम् अपेक्षा कर्मस्य आरम्भः इति सिद्धान्तिनो अभिमतम्। तन्न उपपद्यते कर्मविचारः धर्ममीमांसायाः पूर्ववृत्तम् अपेक्ष्य अस्य शास्त्रारम्भः इति सिद्धान्तिनो अभिमतम्। तन्नोपपद्यते कर्मविचारस्य अत्र उपयोग अनिरूपणात् कर्मविचारस्य अत्र उपयोगः नास्ति। अस्माकं मते तु सर्वथा विरुद्धः कर्म इत्यस्य अत्यन्तविरुद्धस्वभावयोः स्वभावात् अत्यन्तविरुद्धस्वभावयोः इतरेतरभावान् भवति। कर्मणा बध्यते जन्तुः विद्यया च विमुच्यते तस्मात् कर्मणि कुर्वन्ति यतयः पारदर्शिनः। तो अत्र कश्चित् पारम्पर्यं नास्ति। विचारस्य अत्र उपयोगानिरूपणात् उत्तमपक्षे प्रक्षालनाधिपङ्कस्य दूरात् अस्पर्शनं वरम् प्रक्षालनाधिपङ्कस्य दूरात् अस्पर्शनं वरम् इति न्यायेन कर्मप्रहाण सर्वकर्मप्रहाणपूर्वकं ज्ञाननिष्ठया अवस्थानम् एव तावत् उत्तमः पक्षः। तथा कथयति कर्मणा तत्र क्वापि न निरूपितम् अनिरूपणात् तत्र पूर्ववृत्तं धर्मविचारस्य पूर्ववृत्तत्वं न सिद्ध्यति। न तावत् चित्तशुद्धौ उपयोगः आराधनपूर्वकं फलाभिसन्धिरहितकर्मणा चित्तशुद्धिः स्यात् तेन विवेकवैराग्यपरिपाकेन ज्ञाने अधिकारः भवति। अधिकारः सिद्ध्यति तच्च न स्वीकृतम्। शुकादि ब्रह्मवत् सहसा ज्ञानमपि वर्तते। तावत् चित्तशुद्धौ उपयोगः केषां कर्मणां कर्मविचारस्य चित्तशुद्धौ उपयोगः कर्मान्तरानुष्ठितकर्मभिरपि तत्सम्भवेन तदर्थमैहि कर्मविचारान् अपेक्षणात्। अग्रे पठ्यताम्। नापि नित्यानित्य वस्तु विवेके पूर्ववृत्तं चतुर्विधं पूर्ववृत्तम् अत्र प्रोक्तम् एकैकं कृत्वा तदनन्तरम् एतेषाम् एकैकं कृत्वा एतेषां निरासः क्रियते। शङ्का चतुर्विधा शङ्का। एकस्तु तत्र पूर्ववृत्तं कर्मविचारस्य पूर्ववृत्तत्वं
तत्र तच्च खण्डितं कर्मविचारस्य उपयोग अनिरूपणात्। ये कर्मणा तत्पुरा भव्यो हि किं कर्मविचारस्य ब्रह्मविचारस्य कश्चित् पौर्वापर्यं नास्ति इति पुरापि मीमांसितम्। पूर्ववृत्तमपि क्षस्य शास्त्रस्य इति सिद्धान्तो तन्नोपपद्यते। कर्मविचारस्य अत्र उपयोग अनिरूपणात् न तावत् चित्तसिद्धौ उपयोगः। जन्मान्तर अनुष्ठितकर्मभिरपि तत्सम्भवेन चित्तशुद्धिः केषाञ्चित् कर्मठानामपि चेतांस्य शुद्धानि भवन्ति। केचन किमपि ज्योतिष्टोम नित्यनैमित्तिकदर्शपूर्णमासादौ अदीक्षिताः अपि शुद्धचित्ताः उपलभ्यन्ते। तत्र जन्मान्तरानुष्ठितकर्मभिः एवं चित्तशुद्धिर्भवति इति अनुमीयते। तत्सम्भवेन तदर्थम् ऐहिककर्मविचार अनपेक्षणात्। द्वितीयः पक्षः। तृतीयः नापि नित्यानित्यवस्तुविवेके पूर्ववृत्तत्वम्। यदि नित्यानित्यवस्तुविवेके विवेके जाते तन्नित्यत्वप्रतिपादकवाक्येभ्यः अनित्यत्वप्रतिपादकवाक्यानां बलवत्वनिर्णयोपयोगिन्यायस्य तत्र अनिरूपणात्। अक्षय्यम् इत्यादि अक्षय्यम् अवै चातुर्मास्याजिनः सुकृतं भवति एकः। तत्र किं नित्यत्वपक्षे अक्षय्यं नित्यत्वं। द्वितीयं भवति अनित्यत्ववाक्यं यावत् सम्पादम् उषित्वा। ये सम्पादनाम् आहुतयः दीयन्ते यावत् संख्याकाः सम्पादाः पद्मौ प्रास्यन्ते तावत् वर्षपर्यन्तं स्वर्गे लोके निवसति। तदनन्तरं ततः किं भवति पुनर्जन्म पुनः स्वर्गलोकं कुशालं क्षीणे पुण्ये मर्त्यन्ति। तदनित्यत्वप्रतिपादकवाक्यानां बलवत्वनिर्णयोगिन्यायस्य तत्र निरूपणात्। कथमः पक्षः बलवत्तरः इति न निरूपितं, तस्य निरूपणं तत्र न कृतम्। तृतीया शङ्का अतः चतुर्थी शङ्का अतः सिद्धान्ते अभिमत ब्रह्मविषयत्याद्यापेक्षवत् तदभिमत पूर्ववृत्त संबंधापेक्ष इति न काचित् असंगति। अतः सिद्धान्त्यभिमत ब्रह्मविषयत्वादि विषयत्वादि आक्षेपवत् सिद्धान्तिनः यत् अभिमतं ब्रह्मैव अत्र विषयत्वं तत् ब्रह्मविषयत्वादि अपि आक्षेपवत्। ब्रह्मविषयत्व आक्षेपः अत्र ब्रह्मविषयत्वे प्रसिद्धं अनतिप्रसिद्धं सन्देहजालसमारूढं वर्तते। तदैव अत्र विषयः इति यत् प्रोक्तं तद् अभिमतपूर्ववृत्तसम्बन्धाक्षेप इति न काचित् असङ्गतिः। तद्वत् ये पूर्ववृत्तसम्बन्धे यः आक्षेपः क्रियते पूर्ववृत्तत्वाभावं स्थापयितुं तत्र न काचित् संगतिः अर्थात् सुसंगतम् एतत्। एतत् शङ्काचतुष्टय परिहारार्थम् आद्यसूत्रं प्रवृत्तम् इत्यवतारयति श्रोत्रजनेत्यादिना श्रोत्रजनमनःशङ्काशोकसमुन्मूलनाय किं वर्तते श्रोत्रजनमनःशङ्काशोकसमुन्मूलनाय सर्वज्ञशिखामणिना भगवता व्यासेन समवतारादितमिदं सूत्रम्। यद्यपि जैमिनीयेन धर्मविचारेण गतार्थशङ्कापि अविवहित विषयासम्भवशङ्कैव तथापि सा सूत्रकृता न निराकर्तव्या इति प्रागेव भाष्यकृता निराकृता। जैमिनीय धर्मविचारेण गतार्थशङ्का अपि अव्यवहित गतार्थशङ्का अपि अव्यवहित विषयासम्भवशङ्का एव अस्य जातं निरासः। तथापि सा सूत्रकृता
न निराकर्तव्या इति प्रागेव भाष्यकृता निराकृता। तथा तो ब्रह्म जिज्ञासा अत्र एकैकशंका अवलंबन पूर्व पक्ष निराकरणार्थं किमधिकरण चतुष्टयं विवक्षितम् इत्याकांक्षायामाह इदमेकमिति। इदमेकम् अधिकरणम्। इदम् एकम् इति भाष्यम्। अग्रे पठ्यताम्। इदं शास्त्रं नारम्भणीयम् पूर्वपक्षस्यैक अर्थावलम्बनत्वात् अनारम्भन हेतूनां बाहुल्येपैकाधिकरण्यम् उक्तम्। तत्र अनारम्भ हेतूनां बाहुल्यं बहुविधं प्रोक्तम्। अनारम्भ हेतूनां पूर्वपक्षेण तत्र बाहुल्येपि एकाधिकरण्यम् उक्तं। तत्र एकस्मिन्नेव अधिकरणे समाविष्टम्। पूर्वपक्षः यथा शाखान्तराम्नाथ कर्मभेद पूर्वपक्षस्यैकार्थावलम्बनत्वात् पूर्वपक्ष हेतूनां नामरूप धर्म विशेष पुनरुक्ति निंदा शक्ति समाप्ति वचन प्रायश्चित्तानि अर्थदर्शनात् अन्यार्थदर्शनात् प्रायश्चित्त अन्यार्थदर्शनात् प्रायश्चित्त अन्यार्थदर्शनात् शाखान्तरे कर्मभेदस्यादिति नाम रूप धर्म विशेष पुनरुक्ति निंदा शक्ति समाप्ति वचन प्रायश्चित्तानि अर्थदर्शनात् शाखान्तरे कर्मभेदस्यादिति सूत्रिता अन्यार्थदर्शनात् प्रायश्चित्त अन्यार्थदर्शनात् प्रतिशाखा भिन्नं भिन्नम् अस्य अर्थः क्रियते। तदैव दर्शनात् सूत्रदर्शितानां नामरूपादीनां भिन्नत्वेपि ऐकाधिकरण्यम् इति भावः। तत्र ऐकाधिकरण्यम् एकमधिकरणं किं? तत्र नानात्वे नामरूपधनविशेष इत्यादिषु शाखाभेदेन एतेषाम् अनेकार्थ अन्यान्य भिन्नार्थदर्शनात् शाखान्तरेषु कर्मभेदस्यादिति एकस्मिन् सूत्रे नामरूपादीनां भिन्नत्वेपि एकस्मिन्नेव अधिकरणे येषां समावेशः तद्भवति ऐकाधिकरण्यम्। ऐकाधिकरण्यम् तस्य भावः एकाधिकरणम् एकम् अधिकरणम् ऐकाधिकरण्यम् इति भावः। यद्यपि विषयप्रयोजनाभावहेतुभ्याम् एव अत्र अधिकरणं भाष्ये प्रदर्शयिष्यते तथापि अथ शब्दसूचितस्य पूर्ववृत्तत्वात् तस्मिन्नेव सूत्रे पूर्ववृत्तत्वं कल्पितम्। अथ शब्दसूचितस्य पूर्ववृत्तत्वात् ब्रह्मजिज्ञासा इत्यत्र कर्मणि षष्ट्या संगृहीतयोर् ब्रह्मणो विषयत्व प्रयोजनत्वयोर् बहूपपादनीय सद्भावात् च तयोरेव हेत्वोः तत्र पूर्वपक्षदशायाम् उपन्यासेऽपि सम्बन्धाधिकारी सम्भव हेत्वोरपि पूर्वपक्षे निवेशनेन पूर्णमधिकरणशरीरम् ऊहनीयं ननु ऊहनीयम्। तो अत्र सम्पूर्णे अस्य एकाधिकरणम् एकैव अथा तो ब्रह्म जिज्ञासाधिकरणम् अस्य नाम भवति। तत् कथम् एकाधिकरणे समावेशः कथं भवति? एकाधिकरणे कथं भवति? विषयप्रयोजनाभावहेतुभ्याम् एव अत्र अधिकरणे भाष्ये प्रदर्शयिष्यते। अस्मिन् अधिकरणे एकं सूत्रमेव एकम् अधिकरणं तथापि अधशब्दसूचितस्य पूर्ववृत्तविशेषस्य अतः शब्दसूचितस्य नित्यानित्यविवेकादिसम्भवस्य च तदुभय व्याख्यानेन उपपादितत्वात् इत्यत्र कर्मणि षष्ट्या संग्रहीतयोर् ब्रह्मणो विषयत्व प्रयोजनत्वयोर् बहु उपपाद पूर्वपक्ष निवेशनेन
पूर्णम् अधिकरणशरीरं मोहनीयम्। अस्य एकस्य सूत्रस्य सम्पूर्णम् अधिकरणं कथम्, अधिकरणत्वं कथम्, एकमधिकरणं कथम्? तत्र वादी तत्र असौ प्रत्यवस्थितः ननु आधारोऽधिकरणम् इति प्रसिद्धम्। इदं केषाम् आधार इत्यधिकरणशब्देन उच्यते इत्याकाङ्क्षायां पाणिनीय सूत्रम् अत्र उपन्यस्तम् आधारोऽधिकरणम्। सप्तमे अधिकरणे सप्तमी, अत्र नास्ति किमपि सप्तमी प्रयोजनम्। सम्पूर्णं यद् भवता प्रोक्तम् एकमधिकरणं, वैयाकरणाः अधिकरण इति पदेन किं भवन्ति इति प्रसिद्धम्। इदं केषाम् आधार इत्यधिकरणशब्देन उच्यते इत्याकाङ्क्षायां तत् प्रवृत्तिनिमित्तोपन्यासेन अधिकरणापेक्षित अनवयवान् दर्शयति विषय। सो विषय प्रधान विषय सप्तमी इति साधारणो अर्थः सर्वेपि शाब्दिकाः शाब्दिकानां तु अधिकरणं नाम सप्तमी अधिकरणे आधार सप्तमी आधारशब्दः अत्र तत्प्रसङ्गः एव नास्ति। ब्रह्मजिज्ञासा अस्मिन् षष्ठी विभक्ति वर्तते। ब्रह्मणि ब्रह्मजिज्ञासा कर्मणि षष्ठी। तो ब्रह्मणः विषयत्व प्रयोजनत्वयोर्बहु उपपादनीय सद्भावाच्च ये पूर्वपक्षदशायाम् उपन्यासेऽपि तत्र ये ननु नाम वैयाकरणदृशा अनेन प्रत्याक्षिप्तम्। तो तत्र अधिकरणम् अस्माकं मते दर्शनशास्त्रे अधिकरणं कथं परिभाष्यते इति उद्दिश्य अग्रे वक्ष्यति। विषय संशय पूर्वपक्ष सिद्धांत निर्णय। अनवधारणेनापि क्वचित् पूर्वपक्षः संभवति। सिद्धान्तस्तु निर्णयावसाने एवेति विशेषम् अभिप्रेत्य सिद्धान्त निर्णये इत्युक्तम्। केचित् प्रयोजनेन सहाधिकरणस्य पञ्चावयवान् केषाञ्चित् मते षडवयवः अधिकरणं, केषाञ्चित् मते पञ्चावयवः अधिकरणं, पंचांगम इति केचित् नाम तत्र तु अन्यत्र लिखितं विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं निर्णयः संगतिश्चेति तत्र पूर्वपक्षस्तथोत्तरम् एकस्मिन् एव समाविश्यते। विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं निर्णयः तदुत्तरं सिद्धांत निर्णयश्चेति निर्णयः संगतिः चेति पंचांगम शास्त्रे अधिकरणं स्मृतम्। अत्र केचन किं को आसीत् पंच सहाधिकरणस्य केचित् प्रयोजनेन सह अधिकरणे प्रयोजनम् अपि समाविशन्ति केचन, तेन भवन्ति पञ्चावयवाः। अत्र तु विषयः एकः, संशयः द्वितीयः, पूर्वपक्षः तृतीयः, सिद्धान्तः चतुर्थः, निर्णयसङ्गति इति पञ्चमी। केचन विषय इति प्रयोजनसहाधिकरणेन प्रयोजनं विषय एव प्रयोजनं नियत विषय सहाधिकरणस्य पञ्चावयवान् वदन्ति केचित् संगत्या सह, केषाञ्चित् मते निर्णय एव संगतिः, केषाञ्चित् मते प्रयोजनम् एव विषयः तेन पञ्चावयवाः, केषाञ्चित् मते निर्णय एव संगति। यत्र अस्माकं कोशे सर्वलक्षणसंग्रहे निर्णय इत्यग्रे कोष्टके संगतिः इति लिखितम्। तदुभय संग्रहार्थं वा निर्णीयते नितरां प्राप्यते इति व्युत्पत्त्या निर्णय शब्देन प्रयोजनं विवक्षितम्। संग्रहार्थं वा निर्णीयते नितरां प्राप्यते इति व्युत्पत्त्या निर्णय शब्देन प्रयोजनं विवक्षितं। संगतिः इदानीं निर्णयः असंगतिः पृथक् पृथक् परिभाषितम् अनेन।
शिवार्कमणि दीपिकाकारेण अप्पय्य दीक्षितेन दीक्षित शास्त्राद् शास्त्रद्विकाध्यायपादपेटिका पूर्वाधिकरणरूप प्रतियोगी भेदात् षोडा भिद्यते। संगतिः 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 षट् प्रकारा भवति। पूर्वाधिकरण संगतिः तिरापेक्षा अपवाद दृष्टान्त प्रत्युदाहरणादि भेदेन बहुधा भिद्यते। सा तत्र तत्राधिकरणे स्फुटी भविष्यति। अग्रे यदधिकरणादिषदीनां निरूपणे प्रथमं यः सूत्रपदानि व्याख्यायन्ते यद्यपि अथशब्दस्य अनेकार्थस्य अपि आनन्तर्यार्थत्वं प्रसिद्धतरम्। बहुषु अर्थेषु अथशब्द कृष्ण कार्ष्ण्येषु अथो अथः अथशब्दस्य कति अर्थाः भवन्ति? बहवः पञ्च कृष्ण कार्ष्ण्येषु अथो अथः इति तथा अनन्तरमपि अनन्तरं मङ्गलवाक्यसूचके यस्य संग्रहश्लोकः क्वचित् वर्तते अथः पञ्चश बहुविध अर्थाः सन्ति। अनन्तरं कृष्णे अर्थे कार्ष्ण्ये मंगले वा मंगले कार्ष्ण्ये कृष्णे कृष्ण कार्ष्ण्येषु अथो अथः अथपदस्य एक संग्रह अनन्तरमपि आनन्तर्यं भवति। आनन्तर्यं कृष्ण कार्ष्ण्येषु अथो अथः। अत्र अथशब्दो वयम् आनन्तर्यार्थः। अत्र बहुषु अर्थेषु सत्सु प्रसिद्धतर अर्थग्रहणे च न व्याख्याना अपेक्षा। प्रसिद्धतरः किम्? आनन्तार्यार्थः। आनन्तर्यार्थत्वं तु प्रसिद्धतरम्। तथान्तरेषु सत्सु अपि आनन्तर्यार्थत्वं प्रसिद्धतरम्। विनमामः तावत्। श्वः अच्छा ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने प्रज्ञामेधादिसिद्धिदायिने मायिने नमः। दिवागेशं महाभागानां जी अन्ये दिवाकर दत्तजी भवतां स्वास्थ्यं समीचीनं वर्तते। समीचीनं वर्तते स्वामीजी। अद्य कृष्णन् महाभागा अस्य PDF भवता सर्वेषां कृते प्रेषणीयं वाट्सएप मध्ये। अच्छा नारायण। प्रणम्य। नमस्कार।